अर्वान् चन्द्रममता हवामहे योगोजुद्दनचतस्वजिद्यः मन्नो यज्ञम् वहवैति सस्मास्य कर्मा हरिवो मेधनम् त्वाम् देवीम् वाचमदनयन्त देवास्ताम् विश्वरूपाः प्रसवो वदन्ति स्थानावन्देशमोद्यम् दुहानावेणुर्वागस्मानुपतिष्ठतेतु अयम् मुहूर्तस्य मुहूर्तोऽस्तु या फलानि या फला पुष्पाः पुष्पनी बृहस्पतिप्रसूतास्तानाञ्चम् तकम् महसः फलम् मनोरफलम् पुत्रपौत्र प्रवर्धनम् युष्मान् सम्पूर्णसकलबलावाप्तिरस्तु नवानां ग्रहाणाम् अत्यन्तानुकूल्यता बलसिद्धिरस्तु आयुरारोग्यसिद्धिरस्तु वंशाभिवृद्धिरस्तु पुत्रपौत्राभिवृद्धिरस्तु उन्नत उद्योगाभिवृद्धिरस्तु धनकनक वस्तुवाहनादिसिद्धिरस्तु तथास्तु కొబ్బరి పక్క తీరా కల